राधेकृष्ण ओम श्री गुरुभ्यो नमः श्रीमन्नारायणीयं दशकं नंबर 81 नरकासुरस्य मुक्तिः सुभद्राहरणं च ट्यून् सान्द्रा स्निग्धां मुग्धां सततमपितां लालयन् सत्यभामां यातो भूय सह खलु तया याज्ञसेनी विवाहम् पार्थप्रीत्यै पुनरपि मनागास्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविदायागतो भूः भद्रां भद्रां भवदवरजां कौरवेनार्त्यमाणां त्वत्वाचातामघृतकुहनाम् अस्करी शक्रसूनुः तत्र कृतं फलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहाय तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः काण्डव प्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपति जघृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुतवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरतते देवसन्तर्तनात्याः तत्सोदर्यं वरत भवतः सापि पैतृष्वसेयी पार्थात्यैरपि अकृतलवनं तोयमात्राभिलक्ष्यं लक्षं चित्वा शबरमवृता लक्ष्मणामद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोतत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्गे भामामुपवनमिवारातिभवनं विबन्धन् दुर्गाणि त्रिडितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुता शोणितपुरं मुरस्त्वां पञ्चास्यो जलति वनमध्यातुतपदत् स चक्रे चक्रेण प्रदलितशिरा मंक्षुभवतां चतुर्दन्तैर्दन्ता वलभदिभिरिन्दानसमरं रताङ्गेन चित्वा नरकमगरोस्तीर्णनरकं स्तुतो भूम्या राज्यं सपति भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिगयितनाघानिजपुरीं कलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलां पौमापाहृतकुण्डलं तदतितेर्दातुं प्रयातो दिवं शक्रात्यैर्मगितः समं दयितया द्युस्त्रीषु दत्तक्रियां कृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमदतोषयीदृश इति व्याख्यातुमेवाकृताः कल्पद्रुमं सत्यभामां भवनभुवि सृजन् त्वय्यष्टसहस्रयोषाः स्वीकृत्य प्रत्यकारं विहितबहुवपुर्लालयन् केलिभेदैः आश्चर्यान्नारदालोकितविविधगतिस्
तत्र तत्रापि गेहे भूय सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।